ओम श्री गुरुभ्यो नमः। हरि ओम। ओम परब्रह्मै तु सदा नादृतस्य विरश्मिभिः ससृजे सूर्योगाः विसानो न पृथिवी सस्र उर्वे पृथुप्रते एकमध्ये धे अग्निः इमां वां मित्रावरुणासु वृत्तिमिषन्न कृण्वे असुरानवीयः इनो वा मन्यः पादवीरदब्धो जनञ्च मित्रो याति ब्रुवाणः आवातस्य द्रजातोरन्त इत्यापि पयन्त धेनवो न सूदाः महो दिवः सदा नेजायामानो चिक्रतद्वृषभस्सस्मिन्नोधन् गिरा एतायुन जद्धर्हेत इन्द्रप्रिया सुरथा शूरथायो पर्यो मन्युं निरीक्षतो मिनात्या सुकृतो मर्यमनं ववृत्यां यजन्ते अस्य सख्यं वयश्चनमस्विनस्वरतस्य धामन् विपृक्षो बाबधेन्द्रभिस्तवान् इदन्नमो रुद्राय प्रेष्ठम् आयत्साकं यशसो वावशाना सरस्वती सप्तति सिन्धु माता या शुष्वयन्त सुदुघा सुधाराभिस्वेन पयासा पीप्यानाः तत्येन मरुतो मन्दसानाधियन्तो कञ्चा वाजिनवन्तो मानः परीक्षदक्षाराचरन्त्यवेव्रधन्युज्यन्ते रजिन्नाः प्रवो महीमरमातं कृणध्वं प्रपोषणं विदध्या अन्नवीरं भगन्धियो वितारन्न अस्याः सातो वाजं रातिशाचं पुरन्धिम् अच्छायं वो मरुतश्लोक एत्वच्चा विष्णुन्निषिक्तपामवोभे उत प्रजाये गणते वयोधुर्यूयं पात स्वस्तिभिः सदा नः आपो वाहिष्ठो वहतुस्तवद्धीरतो वाजारुभुक्षणो अमृक्तः भित्रे पृष्ठैः सवानेषु सोमेर्मदे सुषुप्रामहविः प्रणध्वम् भित्रे पृष्ठैः सवानेषु सोमेर्मदे सुषुप्रामहविः प्रणध्वं योऽयं महरत्नं मघवत्सु दत्तस्वरदुषारुभुक्षणो अमृक्तं संयज्ञेषु स्वधावन्तः पिबध्वं विनोरादांसि मतिभिर्दयध्वं वोचीदहिमागवन्देष्णं महो अर्भस्य वसूनो विभागे भाते पूर्णावसूनागभस्ति न सूनृतानि यामतेव सव्याः त्वमिन्द्रस्वयाशारुभुक्षा वाजो न साधुरस्तामे श्रिक्वा भजन्नुते दाश्वां सस्याम ब्रह्मा कृण्वन्तो हरिवो वसिष्ठाः सनीतासि प्रवतो दाशुषे चिद्याभिर्विवेशो हर्यश्वधीभिः वन्मानुते युज्याभिरोते कदा न इन्द्रराजादाशस्येः वासयासेव वेधसस्पन्नः कदा न इन्द्रवचासो बुबोधः अस्तन्तात्याधियारयं सुवीरं वृक्षो न अर्वाण्योहितवाजे अभियन् देवी निरतिश्चिदीशे नक्षन्त इन्द्रं सरदस्सु वृक्षाः उपत्रिबन्धरजरदस्तिमेत्यस्वावेशयं क्नवन्तमत्ताः आनो राधांसि सवितस्तवध्या आराजो जन्तु पर्वातस्य रातौ सदा नो दिव्यः पायस्ये शक्तियूयं पात स्वस्तिभिः सदा नः उदिश्य देवस्याविताया याम हिरण्ययी ममतीयामशिश्रेत नूनं भगो हव्यो मानुषेभिर्वयो रत्ना पुरो वसुर्दधाति उदोतिष्ठ सवितश्रुध्यास्य हिरण्यपाने प्रभृतामृतस्य व्यो उर्वीं पृथ्वी ममतिं सृजानानृभ्यो मर्तभोजानं सुवानः अपिष्टुतस्या विदा देवो अस्तु यमाचित् विश्वे वसावो गृह्णन्ते स नस्तमान्नमस्याश्चनो धाद्विश्वेभिः पातु पायुभिर्निसूरेण अभियन् देव्यतीतरघ्नाते सवन् देवस्यासु पितरुजूषाणा अभिसम्राजो वरो न गृह्णन्त्यभिमित्रासो अर्यमा सदोषाः अभियेमितो वनुषस्सपन्ते रातिं दिवो रातुषा च पृथिव्याः अहिर्भुज्ञा उत न शृणोतु वरोत्रेकाधेनुभिर्निपातु वरोत्रेकाधेनुभिर्निपातु अणतन्नो जास्पतिर्मंसीष्टरत्नं देवस्यास पुत्रीयानः भगामुग्रो वासेजोहावीति भगमनुग्रो अधायाति रत्नं शन्नो भवन्तु वाजिनो हवेषु देवता तामितद्रावस्वर्काः जम्भयन्तो हिंव्रकं रक्षां ससनेमिस्मद्यूयवन्नमीवाः वाजे वाजेवत वाजिनो नो धनेषु विप्रामृतारतज्ञाः अमृतारतज्ञाः अस्य मद्युः पिबत मादयध्वं तृप्तायात पतिभिर्देवयानैः ऊर्ध्वोऽग्निः सोमतिं वस्वो श्रेत्प्रतीचेजोर्निर्देवतातिमेति भेजाते अद्रिरथे विपन्तामृतं मोदान् ईशितो याजाते प्रवावृजेषु प्रया परिहिरे शामा विष्पति इव बीरीटयाते विषामक्तो रुषसः पूर्वहूतो वायुः पूषा स्वस्तये नियुत्वान् जिमया अत्र वसावोरन्तदेवा उरावन्तरिक्षे मर्जयन्तु शुभ्राः
अर्वाक्पत ऊर्जर्यः कृणध्वं श्रोता आधूतस्य जिग्मुषो न अस्य ते हि यज्ञेषु यज्ञियास उमा सधस्तं विश्वे अभिसन्ति देवाः ताङ्गद्धर ऊषतो यक्षज्ञे सृष्टे भगन्ना सत्यापुरन्धिम् आग्ने गिरो दिवा पृथिव्यामित्रं वा हवरो नमिन्द्रामग्निम् आर्यमनमदीतिं विष्णुमेषां सरस्वती मरुतो मादयन्तां रे हव्यं मथिभिर्यज्ञियानां नक्षत्कामं मर्त्यानामसिन्वन् धाता आर्यमावतस्यं सा दासां सक्षीमहि युज्ये भृणुदेवैः नूरोदासेऽभ्यष्टो देवसिष्टे ऋता वा नो वरो नो मित्रोऽग्निः यच्छन्दु चन्द्रा उपमन्ना अर्कं यूयं पात स्वस्तिभिः सदा नः ओ सृष्टिर्विदध्या आसमेतु प्रतिष्ठामन्दधीमहि तुरानां यद्यदेवस्याविता सुवातिस्यामास्य रत्निनो विभागे मित्रस्तन्नो वरो नो रोदासी चद्विभक्तमिन्द्रोर्यमादादातो ऋतेष्टु देव्यतीतीरेक्नो वायश्च यन्नै युवेते भगश्च सेदुग्रोऽस्तु मरतः सुषुष्मेयं मर्त्यं पृषतश्वा अवाथ ते भक्तिः सरस्वती जुनन्ति न तस्या राजः पर्येतास्ति अयं हि नेता वरो नृतस्य मित्रो राजानो अर्यमापोधुः सुहवा देव्यतीतिरनर्वाते नो अम्मः अतिपरिषन्नरिष्टान् अस्य देवस्य मीलिषो वया विष्णोरेषस्य प्रभृते हविर्भिः विदेहि रुद्रो रुद्रियं महित्वय्या सृष्टं वर्तिरश्विनाविरावत् मात्रा पूषन्नाघन इरस्यो वरो त्रियद्रात्रिशाचश्चरासन् मयो भुवो नो अर्वन्तो निपान्तो वृष्टिं परिजिमावातो दधातो नूरोदासेऽभीष्टो ते वसिष्ठे ऋता वा नो वरो नो मित्रोऽग्निः यच्छन्दु चन्द्रा उपमन्नो अर्क्यं यूयं पात स्वस्तिभिः सदा नः प्रातरग्निं प्रातरिन्द्रं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं भूषणं ब्रह्माणस्पतिं प्रातस्वामुत रुद्रं होवेम प्रातरजितं भगामुग्रं होवेम वयं पुत्रमदितेर्यो विधर्ता आद्रश्चिद्यं मन्यामानश्चरश्चिद्राजा आचित्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्याराधो भगेमान्धियमुता वाददन्नः भगप्रणो जनयगोभिरश्वेर्भगप्रणभिर्निवन्तस्याम तेदानीं भगावन्तस्यामोतप्रापित्व उत मध्ये अह्नां तोदीतामगवन् सूर्यस्य वयं देवानां समुतौ स्याम भग एव भगवाङ्गस्तु देवास्तेन वयं भगावन्तस्याम सन्त्वा भगसरवयुज्यो हवीति स नो भगपुरयेता भावेः समत्थरायुषसो नम तदधिक्रावे वुषुचाये पदाय अर्वाचीनं वासुविदं भगन्नो रथ विवाश्वावाजिन आवाहन्तो अश्वावतेर्गोमातेर्न उषासो वीरवाती सदा मुच्छन्तो भद्राः घृतं दुहाना विश्वतः प्रपीता यूयं पात स्वस्तिभिः सदा नः परब्रह्मणो अङ्गेरसो नक्षन्दप्रक्रन्दनुर्ना भण्यस्य वेतो प्रधेनवा उदुप्रतो नवन्त युज्यातामद्रे अध्वरस्य पेषाः सुखस्ते अग्ने सनाविक्तो अध्वा युक्ष्वासुते हरितो रोहितश्च एवासत्मन्नरुषा वीरवाहो हुवे देवानाञ्जनीमाणि सत्तः समूवो यज्ञं माहयन्नमो विप्रहोता मन्द्रोरीरि च उपाके यजस्व सुपर्वणीकदेवाना यज्ञिया मर्मातिं ववृत्याः यदा वीरस्य रेवतो दुरोणेस्य अन्नशीरथीति राचिके तत् सुप्रीतो अग्निस्सुदिधोतमास विषेदातिवारयमियत्यै मन्नोऽग्नेऽध्वरञ्जूषस्वमरुत्स्विन्द्रे युषसङ्कृधीनः आनक्ता बर्हिः सादतामुषा शोषन्तामित् मित्रावरुणाय जेह एवाग्निं साहस्यां वसिष्ठो राजस्कामो विश्वप्स्न्यस्य स्तौत ईशं रयिं पप्रतद्वाजामस्मे यूयं पात स्वस्तिभिः सदा नः प्रवो यज्ञेषु देवयन्तोऽर्च्छन्त्या वा नमोभिः पृथिवी ईषद्यै येषां ब्रह्माण्यसामानि विप्रा विश्वग्वियन्ति मणिनोनशाखाः प्रयज्ञेति हेत्वोनसप्तिरुद्यच्छध्वंसमानसो घृताचेः स्त्रीतपरिहरध्वराया साधूर्ध्वाशुचीं श्रीदेवयोन्यस्तुः आपुत्रासो न मातरं विभृत्राः सा नो देवासो बर्हिषः सदन्तो आविश्वाची विदध्यामणत्वग्नेमानो देवता तामृधस्कः ते शीशपन्दजोषमा यजत्रा ते शीशपन्तजोषमा यजत्रारतस्य धारा सुदुगादुहानाः ज्येष्ठं व अद्य महावसो नामागन्तनसमानसो इतिष्ठ एवानाग्ने विक्ष्वादाशस्य त्वया वयं साहसा वन्नास्कराः रायायुजासा दमादो अरिष्टा यूयं पात स्वस्तिभिः सदा नः धिक्रां वः प्रथममश्विनोषसामग्निं समिद्धं भगामूतये हुवे इन्द्रं विष्णुं पूषणं ब्रह्माणस्पतिमादित्या या वा पृथिवी अपस्वाः धिक्रां
मुनमासा बोधयन्त उदीरानायकिमुपप्रयन्ताः इलान् देवीं बर्हिषि साधयन्तोऽश्विनाभिप्रा सुहवाहुवेम तधिक्रावान् बुबुधानो अग्निमुपब्रव उषसंसोर्यङ्गां रक्तमंश्चतोर्वरो न स बभ्रन्ते विश्वास्मद्दुरुता यावयन्तो धिक्रावाक् प्रथमो वाज्यर्वाग्रे रथानां भवति प्रजानन् संविधान उषसासु येनादित्ये बिर्वर संविधान उषसासूर्येणादित्ये बिर्वसुभिः अनोदधिक्राः पत्यामनत्वतस्य पन्तामन्वे तव ओ शृणोतो नो देव्यं शर्धो अग्निशृण्वन्तु विश्वे महिषा अमूराः आदेवो जातु सविता स्वरत्नान्तरिक्षप्रावहमानो अश्वेः अस्ते दधानो नर्या पुरोणि निवेशयञ्च प्रसवञ्च भूमा उदस्य बाहुः शीथिरा बृहन्ता हिरण्यया दिवो अन्ताङ्गनष्टां नूनं सोऽस्य महिमापानिष्टशोरश्चिदस्मानुतात्पस्यां सघानो देवस्य विता सहावासा विषद्वसो पतिरवसोने विश्रयामानो अमतिमुरोचेमर्थबोधानमदारासते नः इमागिरस्सवितारं सुजिह्वं पूर्णगाभस्तिमीलते सुपानिं चित्रं वयो बृहदस्मेदा धातु यूयं पात स्वस्तिभिः सदा नः मा रुद्राय स्थिरधन्वने गिराः क्षिप्रेषा वे देवाय सुधावने शाल्लाय सहामानाय वेदसे तिक्मायुधाय भरता शृणोतु नः स हि क्षयेन क्षम्यस्य जन्मानस्य म्राज्येन दिव्यश्च चेचाति अवन्नवन्ते रूपानोदरश्च नानमीवो रुद्रज तेरुपानो दुरश्चनानमीवो रुद्रजासूनो भव जाते द्युद्युद्वा सृष्टा दिवस्परीक्ष्मया चराति परिसावृणक्तुनः सहस्रन्ते सुपिबातभेषजामानस्तोकेषु तनायेषु रीरिषः मानोऽवधे रुद्रमापरादामाते भूमप्रसीतो हेलितस्य आनो भज बर्हिषि जीवशंसे यूयं पात स्वस्तिभिः सदा नः आपोऽयं वः प्रथमन्दे वजन्त इन्द्रपाणामूर्मिमकृण्वतेलः तं वो वयं शुचिमरिप्रमद्यग्रतु पुरुषं मधुमन्तं वनेम तमोर्मिमा आपो मधुमत्तमं वोपान्नपादवत्वा श्रेहेमा यस्मिन्निन्द्रवसोभिर्मादयाते तमश्यामते वयन्तो वो अद्य शतपावित्रा स्वधयामदन्तीर्देवीर्देवानामपि यन्ति पाताः ता इन्द्रस्य प्रमीनन्ति व्रता ता इन्द्रस्य नमीनन्ति व्रतानि सिन्धुभ्यो व्यङ्कृतवज्जुहोत या सूर्यो रश्मिभिराततान याभ्य इन्द्रो रादद्गातुमूर्मिं ते सिन्धवो वरीवो धातनानो यूयं पात स्वस्तिभिः सदा नः ऋभुक्षणो वाजा मातयध्वमस्मे नारो मघवानस्वतस्य आवोर्वाचक्रतावो न यातां विभोरथन्नर्यं वर्तयन्तो ऋभुर्भिरभिवस्याम विभो विभविष्यवासा शिवांसे वाजो अस्माङ्गावतु वाजा सा दाविन्द्रेण युजातारुषेम वृत्रं ते पूर्वीरभिसन्तीषासा विश्वाङ्गरयो परतातिवन्वन् इन्द्रो विभ्वाङ्ग्रभुक्षावाजो अर्यशत्रोर्मितत्याकृणवन्विनृम्नं नु देवासो वरेवः कर्तनानो भूतनो विश्वे वासे सजोषाः समस्मेषं वसावोदीरन् यूयं पात स्वस्तिभिः सदा नः समुद्रज्येष्ठाः सल्लसमध्यात् पुनानायन्ति निविशमानाः इन्द्रो या वज्रिवृषभोरराधता आपो ओ देवीरिहमामावन्तो या आपो ओ दिव्या उत वा स्रवन्ति कणित्रीमा उत वा या स्वायुञ्जाः समुद्रार्थाया शुचायः पावकास्ता आपो देवीरिहमामावन्तो या साम्राजावरुणो याति मध्ये सत्यानृते आवपश्यञ्जनानां मधुश्चुतश्रुचा योजाः पावकास्ता आपो देवीरिहमामावन्तो यासु राजावरुणो यासु सोमो विश्वे देवा यासूर्जं वदन्ते वैश्वानरो यास्वग्निः प्रविष्टस्ता आपो देवीरिहमामावन्तो आमां मित्रावरुणेः रक्षतं कुलाय यद्विश्वजन्मान आगन् जकावन्तुर्दृशे कन्तिरोदादे मामां पद्येन रपासा विदत्सरोः यद्विजामन् परुषिवन्दानं भुवादष्टिवन्तो परे कुल्पो च देहात् अक्तिष्ठच्चोचन्नपा भाततामितो मामां पद्येन रपासा विदत्सरोः यच्छल्मलो भवात् यन्नदीषु यदोषादेभ्यः परिजायाते विषं विश्वे देवानि ऋतत्सुवन्तु मामां पद्येन रपासा विदत्सरोः याः पर्वतो निपता उद्वता उदन्वते एरणुदकाश्च याः तास्मभ्यं प्रयासा पिन्नामाना शिवा देवीराशिपदा भावन्तु सर्वा नद्योष्मिदा भावन्तो आदित्यानामवासा नूतानेन सक्षीमहि शर्माणा सन्तामेन नाघास्ते आदित्यत्वे तुरासायिमे यज्ञं धातुशोषामानाः आदित्यासो आदितिर्मादयन्तां मित्रो अर्यमा वरुणो रजिष्ठाः अस्माकं सन्तु भुवानस्य गोपाः पिबन्तु सोममवासेन अद्य आदित्या विश्वे मरुतश्च विश्वे देवाश्च विश्वार्भवश्च विश्वे इन्द्रो अग्निरश्विना तुष्टुवाना यूयं पात स्वस्तिभिः सदा नः आदित्यासो आदितयस्याम पूर्देवत्रासवो पूर्देवत्रासवो मध्यत्रा
यस्यां पूर्देवत्रावसवो आदित्यासो अदिते यस्यां पूर्देवत्र वासवो मध्यत्र सनेम मित्रा वरुणासनन्तो भवे मद्या वा पृथिवी भवन्तः मित्रस्तन्नो वरुणो मामहन्तु शर्म थोकायतनायाय गोपाः मा वो भुजे मान्यजातमेनो मा तत्कर्मवसवो यच्छयद्वे तुरण्यवोङ्गीरसो नक्षन्दरत्नं देवस्य सपुत्रीयानाः पिता च तन्नो महाङ्गजत्रो विश्वे देवाः समानुसोतुषन्त प्रद्या वा यज्ञे पृथिवी नमो अभिसभादा ईले प्रहते जत्रे ते चिद्दिपूर्वे कवयो गृणन्तः पुरो महीदाधिरे देवपुत्रे प्रपूर्वजे प्रपूर्वजे नव्यासीभिर्गीर्भिः कृणोत्वं सदा नेतस्य आनोत्या वा पृथिवी देव्येन जनेन यातं मही वां परोतं तो हि वां रत्नधेयानि सन्ति पुरोनित्या वा पृथिवी सुदासे अस्मे धत्ते यदसंस्कृधूयुयूयं पात स्वस्तिभिः सदा नः वास्तोष्पते प्रतिजानीह्यस्मान् स्वावेशो आनिमीवो भावानः यत्त्वेमहे प्रधितन्नो जुषश्वशन्नो भवद्विपदे चतुष्पते चतुष्पते वास्तोष्पते प्रतरानो नियेदिगयस्मानो गोभिरश्वे बिरन्दो अजरासस्ते सख्ये स्यामपते वा पुत्रान् प्रतेनो जुषस्व वास्तोष्पते शक्मया संसदा ते सक्षीमहिरन्वया गातुमत्या पाहि क्षेम उत योगे वरन्नो यूयं पात स्वस्तिभिः सदा नः मीवः वास्तोष्पते विश्वारूपाण्याविशन् सखा सुषेवा येधिनः यदरुजुनसारमे यददः पीशङ्गयच्छासे वीवभ्राजन्तरिष्टयोपस्रक्वेषु बप्सातो निसुस्वाप तेनम्राय सारमे तस्कारं वा पुनस्सराय स्तोत्रेणीन्द्रसराय सिकिमस्मादुच्छनाय सेनुषुस्वाप त्वं सोकरस्यार्दरद्रि हितवा दरदरतु सोकरः स्तोत्रेणीन्द्रसराय सिकिमस्मादुच्छनाय सेनुषुस्वाप सस्तु माता सस्तु पिता सस्तु श्वासस्तु विश्वतेः सन्तु सर्वे ज्ञातयस्स्त्वयमपि तोजनाः य आस्ते यश्च चराति यश्च पश्याति नोजनाः तेषां सम्मन्मो अक्षाणि यथेदं हर्म्यन्तता सहस्रशृङ्गो वृषभो यस्सामुद्रादुताचारत् तेन सहस्रेणावयं विजनान् स्वापयामसे प्रोष्टेष्यावहेशया नारीर्यास्तल्पशीवारे स्त्रियो याः पुण्यागन्धास्ताः सर्वाः स्वापयामसे स्वप्नस्वप्नाधिकराणे सर्वन्निष्वापयाजनम् आसूरमन्यान् स्वापयाव्यूषञ्जाक्रियापहम् अजागरो नाम सर्पः सर्पिराविशो महान् तस्मिन् सर्पस्सुधीतस्तेन त्वा स्वापयामसे सर्पः सर्पो अजगारः सर्पिराविशो महान् तस्य सर्पात् सिन्धवस्तस्यागाधमाशीमहि कालिको नाम सर्पो नवनागसहस्राबलः यमनुःक्रयः सो जातो ओजो नाराजनवाहनः यदि कालिकदूतस्य यदि काः कालिकात् भायात् जन्मभूमिमतिक्रान्तो निर्विशो याति कालिकः आयाहीन्द्रपथिभिरीलतेभिर्यज्ञमिमन्नो बागते यञ्जुषस्व तृप्ताञ्जाहुर्मातोलस्य वयोषा भागस्ते पैतृष्वसे वपामीव शस्कारं बलावन्तं प्रभुत्वं तमेव राजाधिपतिर्बभूव सङ्कीर्णनागाश् नराणां सुमङ्गल्यं सततं दीर्घमायुः कर्कोटको नाम सर्पो यो दृष्टिविष उच्यते तस्य सर्पस्य सर्पत्वं तस्मै सर्पनमोऽस्तु ते ये दोरोचिरे दिवो ये वासूर्यस्य रश्मिषु येषामप्सु सदस्कृतं तेभ्यः सर्पेभ्यो नमः या ईशावो यातु धाना ये वा वनस्पतिनो ये वा वटेषु शेर्याते तेभ्यः सर्पेभ्यो नमः नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः प्रायुधाः प्रमातिनः प्रवीरामा याविनो बलिनो मिच्छामानाः ये देवानुसूराः पराभावन्तास्त्वन्वज्रेण मघवन्निवारय क्लीं व्यक्ता नरसनीला रुद्रसमर्याधा स्वश्वाः न कीर्ह्येषां जनों शिवेदते अङ्गविद्रे मिथो जनित्रं विश्वपोभिर्मितो वापन्तवातस्वनसश्रेण स्प्रद्रन् एतानि धीरो निन्याचीकेतपुष्णिर्यधूतो महीजपार सावित्सुवीरा मरद्भिरस्तु सनात्सहन्ति पुष्यन्ते नृम्नं यामय्येष्टाश्वाशोऽभिष्टाश्रयाशंविष्ला ओजोऽभिरुग्राः उग्रं वोजस्थिराशवां सदा मरद्भिर्गणस्तु विष्मान् शुभ्रो वर्षाश्माक्रद्मेमनां सुधुर्निर्मुनिरिव शर्धस्य दृष्णोः सनेमस्मद्धियोतादिद्यं मावो दुर्मतिरिह प्रणङ्नः प्रियावो नामाहुवेतुरा नामाय त्रिपन्मारुतो वावशानाः स्वायुधा सा युष्मणस्व निष्का उत स्वयं तन्वा अशुम्भामानाः शुचि एव हव्यामारुतु शुचीनां शुचिं मारुतशुचीनां शुचिं हिनाम्यध्वरं शुचिभ्यः तेन सत्यमृतसापा आयन् शुचिजन्मानुशुचायः पावकाः शेष्वा
शेष्वामारतः कातयो वक्षस्रुक्मा उपुशिश्रियानाः विद्युतो न वृष्टिभिरुचाना अनुस्वदामायुधैर्यच्चामानाः परभुज्ञा वैरते महांसि प्रणामानि प्रयज्यवस्तिरध्वं सहस्र्यन्तम्यं भागमेतं गृहमेदीयं मरुतो जुषत्वं यदि स्तुतस्यामरुतो अधीते ताविप्रस्सवाजिनो हवीमन् मक्षुराय सुवीरस्य दातनुचिद्यमन्य आदभदराव अत्या सोनये मरुतस्वञ्च यक्षदृशोऽनुशुभयन्तमर्याः ते हरो मेष्टाशुटावोऽनुशुभ्रा वत्सा सोनप्रक्रीडनः पयोधाः दृशस्यन्तो न मरुतो मृळन्तो वरिवस्यन्तो रोदासी सुमेके आरे गोहान्द्रः वधोवोऽस्तु सुम्नेभिरस्मे वासवो न मध्वम् आवो होताजो हवीत सप्तसत्राचीं रातिं मारुतो गुणानः य ईवातो वृषणोऽस्ति गोपास्सो अद्वायावि हवतेयो उक्तेः यावी हवदेव उक्तैः मे तुरं मरुतो रामयन्ति मे सहसः सानामन्ति मे शंसं मनुष्यतो निपान्ति गुरुद्वेषो अरारुषे रदन्ति मे रद्रञ्चिन् मरुतो जनन्ति ब्रह्मिञ्चिद्यतापसावो दुषन्ता अपावादत्वं वृषणस्तमां सिदत्तविश्वं तनायन्तोकमस्मे मा वो दात्रान् मारुतो निरामा मा पश्चात् तत्मरुत्यो विभागे आनस्पार्हे बाजतनावसव्ये ये यदीं सुदातुं वृषणो वो अस्ति संयधनन्तमन्युभ्रजना शूरा आयिह्वीश्वोषाधीषु विक्षो अधस्मानो मरुतो रुद्र्या अधस्मानो मरुतो रुद्र्यासस्त्रातारो भूतप्रतानास्वर्यः भूरि चक्रमरुतः पित्राण्युक्तानि यावशस्यन्ते पुराचेते मरद्भिरुग्रःप्रतानाससाल्लः मरद्भिरित्सनीता वाजमर्वा अस्मे वीरो मारुतशुष्म्यस्तुजनः नायो असुरो विधर्ता अपोयेन सुक्षतयेतरे माधस्वमोको अभिवस्याम तन्न इन्द्रो वरुणो मित्रो अग्निरापोषाधीर्वणिनो तुषन्त शर्मन् श्याम मरुतामुपस्ते यूजिम्पादस्वस्तिभिः नः मध्वो वो नाम मारुतय्यजत्राः प्रयज्ञे शुशवासामतन्ते ये रेजयन्ति रोदासी चुदर्वे पिन्वन्तुत्संयतया सुरग्राः चेतारो हि मरुतो अग्नन्तं प्रणेतारो यजामानस्मन्मा अस्माकमद्य वितथेषु परिहिरा वीतये सततप्रियानाः नैतावादन्ये मरुतो यथे मे भ्राजन्ते रुक्मैरायुधैस्तनूभिः आरोदासी विषः तेषु वेगं रधक्सावो मरुतो दिद्युदस्तयद्वागः पुरुषदाकराम मा वस्तस्यामपि भूमायजत अस्मे वो अस्तु सुमतिश्च निष्ठा चिदत्र मरुतोरणन्तान् वद्यासु शुचाजः पावकाः प्रणवत सुमतिभिर्यजत्राः प्रवाजे विस्तिरत पुष्यसेनः तुस्तुदासो मरुतो व्यन्तु विश्वेभिर्नामाभिर्नरो हवींषि ददातु नो अमृतस्य प्रजायै जकृतराय सूनुता मघानि आस्तुतासो मरुतो विश्वा ऊति अच्छा सूरीन् सर्वता ताजिगात येन स्त्वना शुतिनो वर्धयन्ति यूयं पात स्वस्तिभिः सदा नः प्रसाकमुक्षेर्चदा गणाय यो देव्यस्यतां नस्तविष्मान् तक्षोदन्ति रोदासी महित्वा नक्षन्ते नाकन्निरृतेर्वंशात् जनोऽस्तित्वमरुतस्त्वेष्येण भीमा सस्तवीमन्वो यासः बृहद्वयो मघवद्भ्यो ददत् बृहद्वयो मघवद्भ्यो ददात जुजोषन्निन्मरुतसुष्टितिन्नाः गतो नाद्वावितीराति जन्तुं प्रणस्पार्हाभिरूतिभिस्तिरेत युष्मोतो विप्रो मरुतश्रुतस्वी युष्मोतो अर्वासहोरिसहस्रे युष्मोतः सम्रालुतः हन्ति वज्रासोत सन्ति विश्वो वो मन्भजते स्वरदृग वो मघवद्भ्यो ददात जुजोषन्मरुतसुष्टितिन्नाः गतो नाद्वावितीराति जन्तुं प्रणस्पार्हाभिरूतिभिस्तिरेत युष्मोतो विप्रो मरुतश्रुतस्वी युष्मोतो अर्वासहोरिसहस्रे युष्मोतः सम्रालुतः हन्ति वृत्रं प्रदद्वो अस्तु दूतयो देष्णं ताङ् आर्द्रस्यामीलुषो विवासे कुविनं सन्ते मरुतः पुनर्नः यत्सस्वर्ता जिहीलिरे यदाविरवततेन इमे तुराणां प्रसावाजसुष्टुतिर्मघोनामिदं सोक्तं मरुतो जुषन्त आराचिद्वेषो वृषणो युयोतयूजं पात स्वस्तिभिः सदा नः यन्त्रायत्व इदमीदं देवा सोऽयञ्छनयात तस्मा अग्ने वरुणमित्रार्यामन्मरुतः शर्मा यच्छत युष्माकं देवा अवसाहानि प्रिय ईजानस्तारतिद्विषाः प्रसक्षयन्तिरते विमहीरिषो यो वो वरायदाशाति नैवश्चरिमञ्चने वसिष्ठः परिमंसाते अस्माका मध्यमारुतस्सुते सजा विश्वे पिबदकामिनाः
नहि व ऊतिप्रदाना सुमर्ध्याति यस्माराध्वन्नरः अभिवावर्तत्सुमतिन्नवीयसेतु यातपपीशवः ओषगृष्विरादसो यातनान्धांसि पीतये मा वो हव्यामारुतोररे कम्मोष्वा अन्यत्रागन्तना आचानो बरेः सदाता विताचानस्पारः निदाता वेवसो अस्त्रयधन्त्वमरुतः सौम्ये मधु स्वाहेहमादयाद्वै सश्वश्चिद्दितन्वा अशुम्भामाना हंसासो नीलापृष्टापप्तन् विश्वं शर्धो भितो मानुषे धनरोणरण्वा सवाने मदन्तः यो नो मरुतो अभिदुरहनायुश्चिरश्चित्तानि वसवो जिगांसते दुरः पाशां प्रति समोचेष्टतपिष्टेन हन्माना हन्तनाथं सान्तापनायिदं हविर्मरुतस्तज्जुजुष्टना युष्माकोतीरीषादसः गृहमेधास आगातमरुतो मापाभूतना युष्माकोतीसूदानवः इहेहावस्वतवसः कवायः सूर्यत्वचः यज्ञं मारुत आवृणे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वार्कमेव वन्दानां मृत्योर्मक्षेयमामृतात् ॐ यदद्य सूर्यप्रभो नागाः हरिः ॐ।